दर्शनं देवदेवस्य दर्शनं पापनाशनं दर्शनं स्वर्गसोपानम् दर्शनं मोक्षसाधनम् दर्शनेन जिनेन्द्राणां साधूनां वन्दनेन च न चिरं तिष्ठति पापम्, छिद्रहस्ते यथोदकम् वीतरागमुखं दृष्ट्वा पद्मराग समप्रवम् नैकजन्म कृतं पापम् दर्शनेन विनश्यति दर्शनं जिन सूर्यस्य संसारध्वान्तनाशनम् बोधनं चित्त पद्मस्य समस्तार्थ प्रकाशनम् दर्शनं जिन चन्द्रस्य सद्धर्मामृतवर्षणम् जन्मदाह विनाशाय वर्धनं सुखवारिदे जीवादितत्त्वप्रतिदर्शकाय सम्यक् मुख्याष्ट मुराश्रया प्रशान्तरूपाय दिवम् निरुद्धाध्वनि नमः अनन्तानन्तसंसारा न कारणं तचिनराजपदा तस्मरणं शरणीश्व अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् धात्म्यभावे रक्ष